यज्ञोपवीतं परमं पवित्रं प्रजापतेय सहजं पुरस्तात्। आयुष्यमग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। नवभिस्तन्तुभिर्युक्तं त्रिगुणं देवतामयम् उपवीतं मया दत्तं गृहाण परमेश्वर। श्री स्वामिनारायण परमात्मने नमः। यज्ञोपवीतं समर्पयामि। ચંદનમ, ધામધામી અને મુક્તોનું ચંદનથી પૂજન કરવું. चन्दनं मलयोद्भूतं कस्तूर्यगरुसंयुतं कर्पूरेण च सम्मिश्रं लेपनं स्वीकुरु प्रभु। श्री अक्षर पुरुषोत्तमाय भक्तमण्डल सहिताय चन्दनं समर्पयामि। श्रीवासुदेव विमलामृतधामवासं नारायणं नरकतारणनामधेयं श्यामं सितं द्विभुजमेव चतुर्भुजं च त्वां भक्तिधर्मतनयं शरणं प्रपद्ये। शिक्षार्थमत्र।